गणेशपुराणं क्रीडाखण्ड अष्टषष्टितमोऽध्यायः। अस्त्रयुद्धम्। कवच ततो दैत्यो बाणयुगं मन्त्रयामास सादरम् निद्रास्त्रेण तदा चैकं गन्धर्वास्त्रेण चापरम् वामजानुं पुरस्ताप्य ज्यामाकृष्य सजर्जतो तयो शब्देन सहसा चकम्पे भुवनत्रयम् एकः सैन्ये निपतितो परो देव समीपतः ततस्तालामृदङ्गाश्च गन्धर्वां सरसंस्तता गाननृत्याणि चित्राणि पुरोपश्यत् विनायकः पतितानि च शस्त्राणि न बुबोध करात्तदा मोहितो मञ्जुलरवैः कर्तव्यं नाभ्यपद्यत सैनिका सुषुपुः सर्वे निद्रास्त्रेण विमोहिताः निशामुखे यथा बाला अव्यवस्थं हि शेरते स्त्रियोऽपि चाथ ता सर्वाः सुषुपुर्विगतत्रपाः देवान्तको पश्य देवं जहर्ष च जघर्ज च ततः संस्थापयामास गुल्माणि परीतो बहु देवसैन्यस्य महतो बलिवीरयुतानि च चक्रे कुण्डं त्रिकोणं च भूमिसाधनपूर्वकम् अश्रुकुम्भान् समानीय शतसङ्ख्यान् प्रयत्नतः स्नात्वा पद्मासनं चक्रे नानाप्रेतेषु सादरम् दैत्यान्निहत्य शतशो मांसराशिं महत्तरम् चकाराभिचरं दैत्यो वह्निं स्थाप्य यथाविधि दिगम्बरो जहावथ मांसानि मन्त्रपूर्वकम् सहस्रेतो हते पश्चात् बलिपूर्णाहुतिं च यः चकार कुण्डमध्ये स्वपश्यच्छक्तिं क्षुधातुराम् नरमांसानि तस्यै स ददौ पातुं च तान् घटान् अतृप्तां तां परिज्ञाय प्रेतानन्यानथार्पयत् ततः स बहिरायाता व्योमकेशी भयङ्करा शीलागर्तनेत्राति करालवदनारुणा वाच परमप्रीता नादयन्ति दिशो दश तृप्तास्मि रक्तमांसैस्ते न भयं विद्यते क्वचित् तामुवाचाथ दैत्योऽपि पुपोजे भक्तिभावतः उपचारे षोडशभिः प्रणिपात पुरःसरम् ततो दिव्याम्बरधरो नानालङ्कारभूषितः देव्याङ्कं समासाद्य जगर्ज बलवत्तरम् सोड्डीयतेन सहिता नभस्येव स्थिताभवत् नानाशस्त्रधरासोऽपि
धनुर्बाणधरो बभो तामुवाच रौद्रकेतु पुत्र परमहर्षितः कश्यपस्य स्यात्मजो बालश्चञ्चलो बहुलं पुरा कश्यपस्यात्मजो बालश्चञ्चलो बहुलं पुरा इदानीमत्र किं तेन कर्तव्यं कुचरेण मे इदानीं सर्वसैन्यानि नाशयिष्ये तवाग्रतः एवं ब्रुवति दैत्येन्द्रे काशीराजो शृणोद्वचः ततो विनायकं राजा बोधयामास सादरम् काशीराजोवाच भूतभव्य भविष्यज्ञ कथं मायां न बुध्यसे गान्धर्वी दैत्यरचितां कथं सक्तोऽसि तत्र वै देवान्तकेनाभिचरा निर्मितां राक्षसीमिव सा सैन्यं नाशयिष्यति ते सावधानमना भव कवच एवं नृपवच श्रुत्वा सावधानमना विभुः बुद्ध्वा तज्ज्ञानदृष्ट्यैव सर्वं मायामयं तदा शरद्वयं विनिष्कृष्य मन्त्राभ्यां परिमन्त्र्य च घण्टास्त्रेण खगास्त्रेण श्रोत्राकर्षणसम्भ्रमात् विनायकमुमोचथ तौ बाणौ वेगवत्तरो गर्जन्तौ घनवद्रुक्म पुङ्कैमारुतवेगिनो सह चात्तदयन्तो च सहसाच्छादयन्तो च सहस्रकरमण्डलम् घण्टानादसमभवन् महान् सर्वविमोहनः ततो घण्टास्वनान् श्रुत्वा प्रोत्तस्थो सर्वसैनिकाः सिद्धय सर्ववीराश्च युयुधु शत्रपाणयः अपरस्तस्य सैन्येषु मुक्तो बाणखगास्त्रतः ततः खगा प्रादुरासन्नानारूपा महोजसः पक्षवातेन तेषां तद्गान्धर्वं लयमागतम् अन्धकारं यथा सूर्य सरतेरुदयान्मुने ततस्ते पक्षेण सर्वे बभक्षुर्दैत्यसैनिकान् पक्षाघातः हता केचिच्चञ्च्वग्रविक्षताः केचिद्भीत्यैव पतिता दैत्या प्राणान् विहाय च आहाकारो महानासीत् दैत्यसैन्येषु सर्वशः ततो देवान्तकोरोषात् खड्गास्त्रं प्राहेणोत्तदा तस्य ध्वनिं समाकर्ण्य चक्षुभे सैन्यसागरः दिग्गजाश्च ततः खड्गा असङ्ख्याता विनिसृताः वह्निमन्तश्च सङ्घटात् सेनयोरुभयोरपि अग्निदग्धास्तदा देवा निपेतुर्धरणीतले खगाश्च निहता केचित् केचिद्दग्धास्तथाग्निना अपरे ययोरन्तर्धी दिशाश्चाथ चकाशिरे असङ्ख्यखड्गप्रभया
सेनाचक्षुर्महोमुषा खड्गवृष्ट्या विनिहता देवापेतुर्धरातले केषाञ्चिद्बाहवच्छिन्नाः केषाञ्चिन्मस्तकाखराः जठरे जानुभागे च पृष्ठभागे पराहताः निपेतुर्देवपुञ्जेषु मृत्तेषु च गतासवः अष्टसिद्धीकृता सर्वाः सेना एवं विनाशिताः अश्रुङ्नद्यो दशदिशो याता प्रेतवहास्तदा विनायकस्ततो दृष्ट्वा दैत्यस्याद्भुतविक्रमम् बाणं निष्कास्य सुदृढं वज्रास्त्रेणाभिमन्त्र्य च आक्रन्दनेन महता दैत्यसैन्ये मुमोचतम् पर्वताश्च द्रुमास्तस्य शब्देन पतिता भुवि तदस्त्रानलसंयोगात् दिग्दाः समजायत दीप्यमानं सहसा छदयन् रविमण्डलम् पक्षिणो निहता दग्धास्तेजसा तस्य केचन खण्डितं तेन सहसा खड्गास्त्रं तत्सहस्रशः निर्ददाह तथा दैत्यसेनां वज्रैरणीकषः सहस्रशो निहन्यन्ते एकया वज्रधारया यतो यतो गमद्दैत्यस्तत्र तत्रापतच्छत चुचूर्णमस्तकान् पादान् हस्तान् स्कन्धान् उरूणपि धरां भित्त्वा गता दैत्यास्तनयप्यथ जघानत एवं सर्वे हता दैत्या वज्रैस्तीक्ष्णसहस्रशः ततो देवान्तकं जग्मुस्तानि वज्राणि सर्वशः सोऽपि बाणं समादाय मन्त्रयामास यत्नतः रौद्रास्त्रेणाथ संयोज्य धनुषकर्षणेन तं ससर्ज परसैन्येषु शिवनामाङ्कितं शुभम् नादयन् गगनं सोत दिशश्च विदिशोऽपि च वमन्नग्ने कणान् दिक्षु प्रलयानलसन्निभः भूलोकादेवलोकाश्च भयाद्यात्ता दिशो दश विनायकस्य सैन्येषु महाकोलाहलो ह्यभूत् तस्मिन्निपतिते बाणे पुरुषो घोरदर्शनः निःसृतो भीषणमुखस्त्रैलोक्यं ग्रासयन्निव जटिलो दीर्घहस्तश्च दीर्घपादो महोदरः धराधरो व्योमगोष्ठो गिरिजिह्वो भयानकः वज्रास्त्रं भक्षयामास क्षणात् स पुरुषो महान् विनायकं हन्तु कामो ययो तस्यान्तिकं क्षणात् ततो विनायकः शीघ्रं ब्रह्मास्त्रं समायोजयत् मन्त्रेण शतसङ्ख्येन सायके वेगवत्तरे आकर्णकर्षणाद्देवो मुमोच सहसा च तम् चकम्पे तस्य शब्देन तारेण भुवनत्रयम्
विस्फुलिङ्गैर्दिशो दग्धा न प्राज्ञायत किञ्चन ततोऽपि पुरुषो यज्ञे तादृशोऽति भयानकः तावुभौ युद्धतो व्योम्नि परस्परजयैषिणो नानाविधं मल्लयुद्धं चक्रतुस्तो महाबला क्षणेनान्तर्हितो चोभौ न दृश्यतेत कुत्रचित् क्षणेनान्तर्हितो चोभौ न दृश्यतेत कुत्रचित् इति श्रीगणेशपुराणे क्रीडाखण्डे अस्त्रयुद्धं नामाष्टषष्टितमोऽध्यायः।